उद्यत्पादसकष्टकान्तिमरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिं वरं हस्ताब्जैः दधतीं त्रिनेत्रविलसद्भक्त्रारविन्दश्चियं देवीं बद्धहिमां सुरत्नमुकुटां वन्दे रविन्दस्थिताम्। ॐ ऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरक सेनानी चिक्षुरकोपाव्ययो योद्धुमथाम्बिकां स देवीं सरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयतः तस्य चित्वा ततो देवी लीलयैव शरोत्करान् जगानप्तुरगान् बाणैर्यन्तारं चैव वाजिनां चिच्छेदद तनुसद्योध्वजं चाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्नधन्वानमाशुगैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मतरोऽसुरः सिंहमागत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगानभुजे सव्ये देवीमव्यतिवेगवान् तस्या खड्गो भृजं प्राप्य पफालनृपनन्दन ततो जग्राकशूलं सकोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलममुञ्चत तच्छूलं स दधातेन नीतं स च महासुरः अते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगामगजारूढश्चामरश्चिदसार्दनः सोऽपि शक्तिं मुमोचाथ तेव्यास्तामम्बिकादृतं हुङ्काराभिगतां भूमौ पातयामास निष्प्रभां भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरशूलं बाणैः सदपि साक्षिणत् ततः सिंहः समुत्पद्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युधे तेनोच्चैः श्रिदसारिणा युध्यमानौ ततस्तौ तु तस्मान् नागान्महीं गतौ युधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात् खमुत्पद्य निपच्य च मृगारिणा करप्रकारेण शिरश्चामरस्य पृथक्कृतम् उदग्रस्य ऋणे देव्या शिलावृक्षादिभिर्गतः दन्तमुष्टितलैश्चैव करालश्च निपातितः देवी क्रुद्धा गतापातैः चूर्णमाया स चोत्ततम् वाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्राः समुग्रवीर्यं च तथैव च महाकनुम् त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी पिडालस्यासि नात्कायात् पातयामास वै शिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्नेयमक्षयम् एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् काञ्चित्तुण्डप्रकारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडितां शान्यां शृङ्गाभ्यां च विदारितान् वेगेन काञ्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्या कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्य खुरक्षुण्डमहीतलः शृङ्गाभ्यां पर्वतानुच्चां चिक्षेप च ननाद च वेगभ्रमणभिक्षुण्णा महीतस्य व्यसीर्यत लाङ्गूलेन कतश्चाब्धिप्लावयामास सर्वतः तुतः शृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनाः श्वासानिलास्ताशतसो निपेतुर्नभसोऽचलाः इति क्रोधसमात्मा तत्मापतन्तं महासुरम् दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् साक्षिप्त्वा तस्य वैपासं तं बबन्ध महासुरं तद्याज माकिशं रूपं सोऽभिबद्धो महामृधे ततः सिंहो भवः सद्यो यावत् तस्याम्बिका शिरः
चिनत्तितावत् पुरुष खड्ग पाणिरदृश्यत ततये वासुपुरुषं देवी चिच्छेदसायकैः तं खड्मचर्मणा सार्धं ततः सोभून्महागजः करेण च महासिंहं तं चकर्ष जगर्च च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिशं वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरम् तत क्रुद्धा जगन्माता चंडिका पानमुत्तमं पपौ पुनः पुनश्चैव जघासारुणलोचना ननर्थ चासुरस्सोऽपि बलवीर्यमदोत्थतः विषाणाभ्यां च चिक्षेप चंडिकां प्रतिभूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तं वधोद्धूतमुखरागाकुलाक्षरं देव्युवाच गर्ज गर्ज क्षणं मूढमधु यावद्विवाङ्ग्यहं मया त्वय्य तेऽत्रैव गर्जिष्यन्त्यासु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनवताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिश्रान्त एवासि देव्या वीर्येण संहृतः अर्धनिश्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरच्छित्त्वा निपातितः ततो काकाकृतं सर्वं दैत्यसैन्यं न नाशतत् प्रकर्षं च परं जग्मुः सकला देवतागणाः तुष्टुवुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननतुश्चाप्सरोगणाः ॐ